नमस्ते प्रिय प्रेक्षकाः। अतः श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः सप्तमः श्लोकः एव अहमत्र पठामि। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। अतः श्लोकस्य पदच्छेदः यदा यदा हि धर्मस्य ग्लानिः भवति भारत अभ्युत्थानम् अधर्मस्य तदा आत्मानं सृजामि अहम्। अनन्तरं श्लोकस्य अन्वयः हे भारत यदा यदा धर्मस्य ग्लानिः अधर्मस्य अभ्युत्थानं भवति तदा तदा अहम् आत्मानं सृजामि हि। अन्ते श्लोकस्य सारांशश्च भगवान् इत्थम् अर्जुनं प्रति उपदिशति। भो भारत यदा यदा धर्मस्य च्युतिः अधर्मस्य अभिवृद्धिश्च जायते तदा तदा मम जन्म सम्भवति। धन्यवादः।